श्री अन्नपूर्णा मंत्रस्तवः श्री दक्षिणमूर्ति उवाच अन्नपूर्णा मनुं वक्ष्ये विद्या प्रत्यंगमीश्वरी यस्य श्रवणमात्रेण अलक्ष्मीर्नाशनयाप्नुयात् प्रणवं पूर्वमुच्चार्य मायां श्रीयमथोच्चरेत् कामं नमः पदं प्रोक्तं पदं भगवतीत्यथ माहेश्वरी पदं पश्चाद् अन्नपूर्णेत्यथोच्चरे उत्तरे वह्नि दयितां मंत्र एष उदीरितः ऋषिः ब्रह्मास्य मंत्रस्य गायत्री छंद ईरितम् अन्नपूर्णेश्वरी देवी देवता प्रोच्यते बुधैः माया बीजं बीजमाहो लक्ष्मी शक्तिरितीरिता कीलकं मदनं प्राहुर् मायया न्यासमाचरे रक्तां विचित्रवासनां नवचंद्रचूटां अन्नप्रदाननिरतां स्तनवारनं राम अन्नप्रदाननिरतां नवहेमवस्त्रां अम्बा भजे कनकमौक्तिकमल्यशोभां नृत्यान्दमिन्दशकला वरणं विलोक्य हृष्ट्यां भजे भगवतीं भवदुःखहन्त्रीं आदाय दक्षिणकरेण सुवर्णदर्पं दुग्धान्नपूर्णमितिरेण चरत्नपात्रम् एवं ध्यात्वा महादेवीं लक्षमेकं जपेन्मनुं दशांशमन्नं जहुयान् मंत्रसिद्धिर्भविष्यति एवं सिद्धस्य मंत्रस्य प्रयोगाश्रुणु पार्वती लक्षमेकं जपेन्मन्त्रं सहस्रैकं हविर्हुने महतीं श्रीयमाप्नोति कुबेरत्रयसन्निभां जप्त्वेकलक्षं मंत्रज्ञो हुने दन्नं दशांशकम् तत्कुलेन समृद्धिस्या दक्षयं नात्र संशयः अन्नं स्पुष्ट्वा जपेन्मन्त्रं नित्यं वारचतुष्टयम् अन्नराशिमवाप्नोति स्वमलव्यापिनीमपि सहस्रप्रजपेद्यस्तु मन्त्रमेतं नरोत्तमः इह भोगान्यथा कामान् भुक्त्वान्ते मुक्तिमाप्नुयात् कुलेन जायते तस्य दारिद्र्यं कलहावलिः न कदाचिवप्माप्नोति दारिद्र्यं परमेश्वरी पलाशपुष्पैर्हवन मयुतं यस्य माचरे स लब्ध्वा महतीं कान्तिं वशीकुर्याज्जगत्त्रयं पयसा हवनं मर्त्यो याचरति कालिकः तद्गेहे पशुवृद्धि स्यात् गवश्च बहु दुग्धदा एवं मन्त्रं जपेन्मत्यो न कदाचिल्लभेत् भयम् असौख्यमिश्रयं दुःखं संशयो नात्र विद्यते अविश्येण हुनेद्यस्तु नियुतं मानवोत्तमः सर्वान् कामानवाप्नोति दुर्लभानप्य संशयः अन्नपूर्णा प्रयोगोय मुक्तो भक्तेष्टदायकः किमन्यदिश्चसि श्रोतुं भूयो मे वद पार्वती इति श्री महात्रिपुर सिद्धान्ते अन्नपूर्णा मंत्रस्तवः।